पूरा ध्यान अपनी श्वासों पर लेकर आएंगे। तीन बार धीमा लंबा गहरा सांस लेंगे और छोड़ेंगे। एक बार ओंकार और फिर प्रेयर। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। शांति शांति शांति। धीरे धीरे सामान्य अवस्था में आ जाएंगे। अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपेऽवस्थानम् वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्यय विकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाति वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना वृत्तिर्निद्रा अनुभूतविषया सम्प्रमोषः स्मृतिः
अभ्यासवैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः दृष्टानुषविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परं पुरुषख्यातेरगुणवैतिष्ण्यम् वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विराम प्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेह प्रकृतिलयानाम् श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषाम् तीव्र संवेगानामासन्नः मृदु मध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वर प्रणिधानात् वा क्लेशकर्म विपाकाशैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजम् सा पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्तु
नित्यान् संशयप्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः व्याधिस्त्यान् संशयप्रमादालस्य विरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासा विक्षेपसह भुवः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासा विक्षेपसह भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री करुणामुदितोपेक्षाणां सुखदुःखपुण्यपुण्यविषयाणां भावनातश्चित्तप्रसादनम् मैत्री करुणामुदितोपेक्षाणां सुखदुःखपुण्यपुण्यविषयाणां भावनातश्चित्तप्रसादनम् प्रच्छर्दन् विधारणाभ्यां वा प्राणस्य प्रच्छर्दन् विधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी विशोका वा ज्योतिष्मती विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तम् वीतरागविषयं वा चित्तम् स्वप्ननिद्राज्ञानालम्बनं वा स्वप्ननिद्राज्ञानालम्बनं वा यथाभिमध्यानाद्वा यथाभिमध्यानाद्वा परमाणु परं महत्त्वान्तोष्य वशीकारः परमाणु परं महत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणेरग्रहीतृग्रहणग्राह्येषु ततिष्ठतदञ्जनता समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेरग्रहीतृग्रहणग्राह्येषु ततस्तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः स्मृति परिशुद्धौ स्वरूपशून्ये वार्थमात्रनिर्भाषा निर्वितर्का स्मृति परिशुद्धौ स्वरूपशून्ये वार्थमात्रनिर्भाषा निर्वितर्का
एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम् सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम् ता एव सबीजः समाधिः ता एव सबीजः समाधिः निर्विचारवैशारद्येध्यात्मप्रसादः निर्विचारवैशारद्येध्यात्मप्रसादः ऋतम्भरा तत्र प्रज्ञा ऋतम्भरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यां मन्यविषया विशेषार्थत्वात् श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् तज्जः संस्कारोऽन्यसंस्कार प्रतिबन्धी संस्कार प्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः। चलिए साधन पाद आरंभ करते हैं। तपः स्वाध्यायेश्वर प्रणिधानानि क्रियायोगः तपः स्वाध्यायेश्वर प्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्यास्मिता रागद्वेषाभिनिवेशाः क्लेशाः अविद्यास्मिता रागद्वेषाभिनिवेशाः क्लेशाः अविद्याक्षेत्रमुत्तरेषां प्रक्षुप्तनुविच्छिन्नोदाराणाम् अविद्याक्षेत्रमुत्तरेषां प्रसुप्तनुविच्छिन्नोदाराणाम् अनित्यासुचि दुःखानात्मसु नित्यसुचि सुखात्मख्यातिरविद्या अनित्या शुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिर्विद्या दृग्दर्शनशक्तयोरेकात्मते वास्मिता दृग्दर्शन शक्तयोरेकात्मते वास्मिता सुखानुशैरागः सुखानुशैरागः दुःखानुशैद्वेषः दुःखानुशैद्वेषः स्वरसवाहि विदुषोऽपि तथारूढोऽभिनिवेशः स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ते
प्रसवहेयाः सूक्ष्माः ध्यानहेयास्तद्वृत्तयः ज्ञानहेयास्तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः सति मूले तद्विपाको जात्यायुर्भोगाः तेह्लादपरितापफलाः पुण्यहेतुत्वात् तेहादपरितापफलाः पुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैरगुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाश्च दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतम् हेयं दुःखमनागतम् दृष्टिदृश्ययोः संयोगो हेयहेतुः दृष्टिदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि द्रष्टादृशी मात्रः शुद्धोऽपि प्रत्ययानुपश्यः द्रष्टादृशी मात्रः शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्य साधारणत्वात् कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामी सक्तयोः स्वरूपोपलब्धिहेतुः संयोगः स्वस्वामी शक्तयोः स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुरविद्या तस्य हेतुरविद्या तदभावात् संयोगाभावो हानं तदृशेह कैवल्यम् तद्भावात् संयोगाभावो हानं तदृशेह कैवल्यम् विवेकख्यातिरविप्लुप्तो
प्लवाहानोपायः विवेकख्यातिर्विप्लवाहानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः यं नियमासन प्राणायाम प्रत्याहारधारणा ध्यान समाधयोष्टावङ्गानि यं नियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयोष्टावङ्गानि अहिंसा सत्यास्तेय ब्रह्मचर्या परिग्रह यमाः अहिंसा सत्यास्तेय ब्रह्मचर्या परिग्रह यमाः जाति देश काल समयानवच्छिन्नाः सार्वभौमा महाव्रतम् जाति देश काल समयानवच्छिन्नाः सार्वभौमा महाव्रतम् शौच सन्तोष तपः स्वाध्यायेश्वर प्रणिधानानि नियमाः शौच संतोष तपः स्वाध्यायेश्वर प्रणिधानानि नियमाः वितर्कवाधने प्रतिपक्षभावनम् वितर्कबाधने प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्गरत्नोपस्थानम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहप्रतिष्ठायां
अपरिग्रहस्थैर्ये जन्म कथन्ता सम्बोधः अपरिग्रहस्थैर्ये जन्म कथन्ता सम्बोधः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः सत्त्वशुद्धि सौमनस्यैकाग्रेन्द्रियजयात्मदर्शन योग्यत्वानि च सत्त्वशुद्धि सौमनस्यैकाग्रेन्द्रियजयात्मदर्शन योगत्वानि च सन्तोषादनुत्तमसुखलाभः सन्तोषादनुत्तमसुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षया तपसः कायेन्द्रियसिद्धिरशुद्धिक्षया तपसः स्वाध्यायात् इष्टदेवता संप्रयोगः स्वाध्यायादिष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वरप्रणिधानात् समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखमासनम् स्थिरसुखमासनम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणम् ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावश्यतेन्द्रियाणाम् ततः परमावश्यकेन्द्रियाणाम् पद स्टार्ट करते हैं। देशबन्धश्चित्तस्य धारणा देशबन्धश्च
चित्तस्य धारणाम् तत्र प्रत्यैकतानता ध्यानम् तत्र प्रत्येकतानता ध्यानम् तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः त्रयमेकत्र संयमः त्रयमेकत्र संयमः तज्जयात प्रज्ञालोकः तज्जयात प्रज्ञालोकः तस्य भूमिषु विनियोगः तस्य भूमिषु विनियोगः त्रयम् अन्तरङ्गं पूर्वेभ्यः त्रयम् अन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्वीजस्य तदपि बहिरङ्गं निर्वीजस्य व्युत्थाननिरोधसंस्कारयोरविभवप्रादुर्भावौ निरोधक्षणचित्तान्वयो निरोधपरिणामः व्युत्थाननिरोधसंस्कारयोरविभवप्रादुर्भावौ निरोधक्षणचित्तान्वयो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रतापरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्य एकाग्रतापरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः शान्तोदिता व्यपदेश्य धर्मानुपाति धर्मी शान्तोदिता व्यपदेश्य धर्मानुपाति धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रयसंयमात् अतीतानागतज्ञानम् परिणामत्रयसंयमादतीतानागतज्ञानम् शब्दार्थप्रत्ययानामितरेतराध्यासात्
प्रत्ययानामितरेतरनाध्यासात् शङ्करस्तत्प्रविभागसंयमात् सर्वभूतरुतज्ञानम् संयमात् सर्वभूतरुतज्ञानम् शब्दार्थप्रत्ययानामितरेतराध्यासात् शङ्करस्तत्प्रविभागसंयमात् सर्वभूतरुतज्ञानम् शब्दार्थप्रत्ययानामितरेतराध्यासात् संयमात् सर्वभूतरुतज्ञानम् संस्कारसाक्षात्करणात् पूर्वजातिज्ञानम् संस्कारसाक्षात्करणात् पूर्वजातिज्ञानम् प्रत्ययस्य परचित्तज्ञानम् प्रत्ययस्य परचित्तज्ञानम् न च तस्सालम्बनं तस्या विषयीभूतत्वात् न च तस्सालम्बनं तस्या विषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुः प्रकाशासंप्रयोगेऽन्तर्धानम् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुः प्रकाशासंप्रयोगेऽन्तर्धानम् सोपक्रमं निरुपक्रमं च कर्म तत्संयमादपरान्तज्ञानमरिष्टेभ्यो वा सोपक्रमं निरुपक्रमं च कर्म तत्संयमादपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि मैत्र्यादिषु बलानि बलेषु हस्ति बलादीनि बलेषु हस्ति बलादीनि प्रवृत्त्यालोकन्यासात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् प्रवृत्त्यालोकन्यासात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनज्ञानं सूर्ये संयमात् भुवनज्ञानं सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानम् चन्द्रे ताराव्यूहज्ञानम् ध्रुवे तद्गतिज्ञानम् ध्रुवे तद्गतिज्ञानम् नाभिचक्रे कायव्यूहज्ञानम् नाभिचक्रे कायव्यूहज्ञानम् कण्ठकूपे क्षुत्पिपासानिवृत्तिः कण्ठकूपे क्षुत्पिपासानिवृत्तिः कूर्मनाड्यां स्थैर्यम् कूर्मनाड्यां स्थैर्यम् मूर्धज्योतिषि सिद्धदर्शनम् मूर्धज्योतिषि सिद्धदर्शनम् प्रातिभात्वा सर्वम् प्रातिभात्वा
प्रतिभाद्वा सर्वम् हृदये चित्तसंवित् हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्तासंकीर्णयोः प्रत्ययाभिशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् सत्त्वपुरुषयोरत्यन्तासंकीर्णयोः प्रत्ययाभिशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् ततः प्रातिभश्रावणवेदनादर्शा स्वादवार्ता जायन्ते ततः प्रातिभश्रावणवेदनादर्शा स्वादवार्ता जायन्ते ते समाधावुपसर्गाभ्युत्थाने सिद्धयः ते समाधावुपसर्गाभ्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः बन्धकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उदानजयाज्जलपङ्ककण्टकादिष्वसङ्ग उत्क्रान्तिश्च उत्क्रान्तिश्च समानजयाज्ज्वलनम् समानजयाज्ज्वलनम् श्रोत्राकाशयोः सम्बन्धसंयमात् दिव्यं श्रोत्रम् श्रोत्राकाशयोः सम्बन्धसंयमात् दिव्यं श्रोत्रम् कायाकाशयोः सम्बन्धसंयमाल्लघुतूलसमापत्तिश्चाकाशगमनम् कायाकाशयोः सम्बन्धसंयमाल्लघुतूलसमापत्तिश्चाकाशगमनम् बहिरकल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः बहिर्कल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मानवयार्थवत्त्वसंयमात् भूतजयः स्थूलस्वरूपसूक्ष्मान्यव्यार्थवत्त्वसंयमात् भूतजयः ततोऽणिमादिप्रादुर्भावः कायसम्पत्तद्धर्मानभिघातश्च ततोऽणिमादिप्रादुर्भावः कायसम्पत्तद्धर्मानभिघातश्च रूपलावण्यबलवज्रसंहननत्वानि कायसम्पत्त रूपलावण्यबलवज्रसंहननत्वानि
ग्रहणस्वरूपास्मितान्वयार्थवत्त्वसंयमादिन्द्रियजयः ततो मनोजवित्वं विकरणभावः प्रधानजयश्च ततो मनोजवित्वं विकरणभावः प्रधानजयश्च सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च सत्त्वपुरुषान्यताख्यातिर्मात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यादपि दोषबीजक्षये कैवल्यम् तद्वैराग्यादपि दोषबीजक्षये कैवल्यम् स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्टप्रसङ्गात् स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्टप्रसङ्गात् क्षणतत्क्रमयोः संयमाद्विवेकजं ज्ञानम् शरणक्रमयोः संयमाद्विवेकजं ज्ञानम् जातिलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः जातीयलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयमक्रमञ्चेति विवेकजं ज्ञानम् तारकं सर्वविषयं सर्वथा विषयं क्रमञ्चेति विवेकजं ज्ञानम् सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यमिति सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यमिति कैवल्य पाद स्टार्ट करते हैं। जन्मौषधि मंत्रतपः समाधिजाः सिद्धयः जन्मौषधि मंत्रतपः समाधिजाः सिद्धयः जात्यन्तरपरिणामः प्रकृत्या पुरात् जात्यन्तरपरिणामः प्रकृत्या पुरात् निमित्तमप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निमित्तं प्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यास्मिता मात्रात् निर्माणचित्तान्यस्मिता मात्रात् प्रवृत्ति
प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषाम् प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषाम् तत्र ध्यानजमनाशयम् कर्मा शुक्लाकृष्णं योगिनस्त्रिविधमितरेषाम् ततस्तद्विपाकानुगुणानामेवाभिव्यक्तिर्वासनानाम् जातिदेशकालव्यवहितानामप्यानन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात् तासामनादित्वं चाशिषो नित्यत्वात् हेतुफलाश्रयालम्बनैः सङ्गृहीतत्वादेशामभावे तदभावः अतीतानागतं स्वरूपतोऽस्त्यध्वभेदाद्धर्माणाम् ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वादवस्तु तत्त्वम् वस्तु साम्ये चित्तभेदात्तयोर्विभक्तः पन्थाः न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात् तदुप्रागापेक्षित्वात् चित्तस्य वस्तु ज्ञाताज्ञातम् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात्
चित्तवृत्तयस्तयोः पुरुषश्चापरिणामित्वात् न तत्स्वाभासं दृश्यत्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये चोभयानवधारणम् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धेरतिप्रसङ्गः स्मृतिसङ्करश्च चित्तान्तरदृश्ये बुद्धिर्बुद्धेरतिप्रसङ्गः स्मृतिसङ्करश्च चितेरप्रतिसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् चितेरप्रतिसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् दृष्टिदृश्ययोपरक्तं चित्तं सर्वार्थम् दृश्ययोपरक्तं चित्तं सर्वार्थम् तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात् तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात् विशेषदर्शिन आत्मभावभावना विनिवृत्तिः विशेषदर्शिन आत्मभावभावना विनिवृत्तिः तदा विवेकनिम्नं कैवल्यप्राग्भारचित्तम् तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तम् मानमेषां क्लेशवदुक्तम् प्रसङ्ख्यानेऽप्यकुशीदस्य सर्वथा विवेकख्यातेरधर्ममेघः समाधिः प्रसङ्ख्यानेऽप्यकुशीदस्य सर्वथा विवेकख्यातेरधर्ममेघः समाधिः ततः क्लेशकर्मनिवृत्तिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्याजगेयमल्पम् तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्याजगेयमल्पम् ततः कृतार्थानां परिणामक्रम समाप्तिर्गुणानाम् ततः कृतार्थानां परिणामक्रम समाप्तिर्गुणानाम्
क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यः क्रमः क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचिते चितिशक्तेरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्तेरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्तेरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा